पीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसं सर्वगं सपूतमश्नाति सदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सोमस्वस्त्या वरुणः समीच्य विशालाक्षा प्रमृणाभिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದಂತಹ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸ್ತಾ ಇದ್ದಾರೆ. ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ತಾಯಿಯ ದಿವ್ಯವಾದ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದೇವೆ. ಪಾಂಚರಾತ್ರ ಆಗಮ ಹೇಳಿದ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ಪದ್ಮಾವತಿಯಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಆಚರಿಸಲ್ಪಡುತ್ತದೆ. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ, ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿರುವಂತಹದ್ದು. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸ್ತಾ ಇದ್ದಾರೆ. ವೇದವೇದ್ಯನಾಗಿರತಕ್ಕಂತಹ ಸ್ವಾಮಿಯನ್ನು ಸ್ತುತಿಸ್ತಾ ಇದ್ದಾರೆ. ಅಂತಹ ಆ ಭಗವಂತನ ಪರಮ ಪ್ರೀತಿಗೆ ಪಾತ್ರಳಾಗಿರುವಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ತಾವು ಕೂಡ ತಮ್ಮ ಭಕ್ತರಿಗೆಲ್ಲರಿಗೂ ಕೂಡ ವಿಶೇಷವಾದ ಅನುಗ್ರಹವನ್ನು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳಲಿಕ್ಕೆ ಅವಕಾಶವನ್ನು ಕಲ್ಪಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ನಾವೆಲ್ಲರೂ ಕೂಡ ಈ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತ್ಯೈ. ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ. ದೇವಸ್ಯ ಸವಿತುಃ ಪರಿಷ್ಕೃತಿಃ ಜೈವಂ ಬ್ರಹ್ಮ ಪೂರ್ವ್ಯನ್ನಮೋ ಭರ್ವಿಶ್ಲೋಕ ಏತಪಥ್ಯೇವ ಸೂರೇಃ ಶೃಣ್ವಂತು ವಿಶ್ವೇ ಅಮೃತಸ್ಯ ಪುತ್ರ ಆಯುಧಾಮಾನಿ ದಿವ್ಯಾನಿ ತಸ್ಥುಃ ಯಸ್ಯ ಪ್ರಯಾಣಮನ್ವನ್ಯಯದ್ಯುರ್ದೇವಾ ದೇವಸ್ಯ ಮಹಿಮಾ ನಮೋಜಸಾ ಯಃ ಪಾರ್ಥೇವಾನಿ ವಿಮಮೇ ಸಯತ ಸೋರಜಾ ಅಗ್ನಸಿ ದೇವಸ್ಯ ವಿತ ಮಾಹಿತ್ವನಾ ದೇವ ಸವಿತಃ ಪ್ರಸೋಭಯಜ್ಞಂ ಪ್ರಸೋಭಯಜ್ಞಪಾತಿಂ ಭಗಾಯ ದಿವ್ಯೋಗಂ ಧರ್ವಃ ಕೇತಪೋಃ ಕೇತನ್ನ ಪುಣಾತು ವಾಚಸ್ಪತಿರ್ವಾಚನ್ನ ಸ್ವದತು ಇಮಣ್ಣೋ ದೇವಸವಿತರ್ಯಜ್ಞಂ ಪ್ರಣಾಯ ದೇವಾವ್ಯಜ್ಞ ಸಖ್ಯವಿದಜ್ಞ ಸತ್ರಾಜಿತಂ ಧನಜಿತಜ್ಞ ಸ್ವರ್ಜಿತಂ
प्रजास्तमग् समर्धय गायत्र न रथन्तरं बृहद्गायत्र वर्तने स्वाहा देवस्य त्वा सवितुः प्रासावेश्विनोर्बाहुभ्यां वोष्णाहस्ताभ्याम् आददे गायत्रेण छन्दसाङ्गिरस्वत्पृथिव्या सदस्थादग्निं पोरेष्य मङ्गिरस्वदाभारा त्वेष्टोभेण छन्दसाङ्गिरस्वत् अभ्रेरसि नार्यसि त्वया वयमग्निज्ञसाख्यमखनेतुं सधस्थ आजागतेन छन्दसाङ्गिरस्वत् हस्त आधाय सभिता बिभ्रदभृग्हिरण्यये अग्निर्ज्योतिर्निचाय पृथिव्या अध्या भारदानुष्टुभेन छन्दसाङ्गिरस्वत् प्रतोर्तं वाजिन्नाद्रवरिष्ठमनुसम्पतम् दिवि ते जन्म परममन्तरिक्षे तव नाभिः पृथिव्यामधियो निरित् विञ्जाथाग्रासभैवमस्मिन् यामे वृषन्वसो अग्निं भरन्तमस्मयुम् योगे योगे तवस्तरं वाजे वाजे हवामहे सखाय इन्द्रमोतये प्रतोर्वण्यह्यवक्रामन्नसस्ते रुद्रस्य गणपत्यं मयो भूरेः पूर्वन्तरिक्षं वेः स्वस्ति गो योतिरभयानि कृण्वन् ओष्णासयुजाः सह पृथिव्या सदस्थादग्निं पोरेष्यमङ्गिरस्वदाभरा अग्निं पोरेष्यमङ्गिरस्वदच्छेमोऽग्निं पोरेष्यमङ्गिरस्वद्भारिष्यामः अन्वग्निरुषसामग्रामख्यदन्वहानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रा च रश्मेननुद्यावाः पृथिवी आततन्था आगत्या वाद्यध्वानग् सर्वामृधो विदोनुते अग्निग् सधस्थे महति चक्षुषा निचेकेशते आक्रम्य वाजिन् पृथिवीमग्निमिच्छरुचा त्वं भूमेः ऋत्वाय न ब्रूहि यतक्षणे मतं वयं यौस्तेः पृष्ठं पृथिवी सधस्थमात्मान्तरिक्षज्ञ समुद्रो योनिः विख्याय चक्षुषा त्वमभितिष्ठपृतन्यतः उत्क्राममहते सौभागायास्मादास्थानाद्रविनोदा वाहजन् पयज्ञस्यामसुमतो पृथिव्या अग्निं खणन्त उपस्थे अस्याः उदक्रमे द्रविणोदा वाज्यर्वाकश्वलोकज्ञ सुकृतं पृथिव्याम् ततः खणेम सुप्रतेगमग्निज्ञ स्वरोहाण अधिनाकमुत्तमम् आत्वा जिघर्मि मनसा घृतेन प्रतिक्षयन्तं भुवनानि विश्वा पृथुन्ते रश्चावयसा बृहन्तं व्यचेष्टमन्नैरभस दृशानाम् आविश्वतः प्रत्यञ्जन्जिघर्म्य रक्षसा मनसा तज्जोषेताम् मर्यस्रे स्पृहयत्वर्णो अग्निर्नाभिमृशेः तन्वाजर्भोराणः परिवाजापतिः कविरग्निर्हव्यान्यक्रमेत् दाधद्रत्नानि दासुषेः परित्वाग्निपुरं वयं विप्रज्ञसहस्य धीमहि दृशत्वार्णं दिवे दिवे भेत्तारं भङ्गुरावताम्
त्वमग्नेद्युभिस्त्वमासु सुक्षनिस्त्वमद्भ्यस्त्वमश्मानस्परे त्वं वनेभ्यस्त्वमोषधेभ्यस्त्वं नृणान्नृपते जायसे शुचिः देवस्य त्वा सवितुः प्रासावेश्विनोर्बाहुभ्यां पोष्णाहस्ताभ्यां पृथिव्या सदस्थादग्निं पोरेष्यमङ्गिरस्वत्खानामि ज्योतिष्मन्दं वाग्ने सुप्रतेः गमजश्रेण भानुना देद्यतं शिवं प्रजाभ्यो हिग्सन्तं पृथिव्या सदस्थादग्निं पोरेष्यमङ्गिरस्वत्खानामः अपां पृष्ठमसि योनिरग्ने समुद्रमभितः पिण्डमानं वर्धमानो महा आच पुष्कर दिवो मात्रय वरिम्ना प्राधस्व शर्मा जस्थो वर्मा जस्थो छद्रे बहुले उभे यजस्वते संवासाधां भृतमग्निं पोरेष्यं संवासाधाग्नस्वर्पिदाः समेचे उरसात्मना अग्निमन्तर्वारिष्यन्ते ज्योतिष्मन्तमजस्रमित् पुरेष्यासि विश्वभारा अथर्वा त्वा प्रथमो निरामन्थदग्ने त्वामग्ने पुष्करादद्यथर्वा निरामन्थदा मूर्ध्नो विश्वस्य वाघताः भुवो यज्ञस्य रजसश्च नेता यत्रानियुद्भ्यः सचसे शिवाभिः दिव्यमूर्धानं ददिशे स्वर्षाज्जिह्वामग्ने चकृषे हव्यवाहम् अभोः अपां पृष्ठमसि योनिरग्नः समुद्रमभितः पिण्वमानं वर्धमानो महा आच पुष्कर दिवो मात्रय वरिम्ना प्राधस्व शर्म जस्थो वर्म जस्थो छद्र बहुले उभे यजस्वते संवासाधां भृतमग्निं पोरेष्यं संवासाधाग्नस्वर्विदाः समेचे उरसात्मना अग्निमन्तर्वारिष्यन्ते ज्योतिष्मन्दमजस्रमित् पुरेष्यासि विश्वभारा अथर्वा त्वा प्रथमो निरामन्थदग्ने त्वामग्ने पुष्करादध्यथर्वा निरामन्थदा मूर्ध्नो विश्वस्य वाघताः भुवो यज्ञस्य रजसश्च नेता यत्रानियुद्भ्यः सचसे शिवाभिः दिव्यमूर्धानं ददिशे स्वर्षा जिह्वामग्ने चकृषे हव्यवाहम् तमोत्वादध्यङ्घृषपुत्र येधे अथर्वणः वृत्रहणं पुरन्दरं तमोत्वापाध्यो वृषा समेधे दस्युहन्तमं धनञ्जयग्रणे रणे सेदाहोतस्वो लोके चेकित्वान् साधया यज्ञज्ञ सोकृतस्य योनोः एवावेर्देवान् हविषा यजास्यग्ने बृहद्यजमाने पयोदाः निहोता होतृषदने विधानस्त्वेषो दे दिवां आसदत्सुदक्षाः अदव्रतप्रमदर्वसिष्ठः सहस्रम्भरस्वचे जिह्वो अग्निः सग्नसेदस्वमहां असिशोचस्वदेवपितामहः मेधोममग्ने अरुषं मे येभ्यसृजप्रशस्तदर्शतम् अपो देवेरुपसृज मधुमतिर्यक्ष्माय प्रजाभ्यः
तासामास्तानादुज्जेहतामोषदयस्वपिप्पलाः सन्तेः वायुर्मातरिष्वाहा दधातोत्तानाय हृदयं यद्विकस्तम् यो देवानाञ्चरस्य प्राणथेन कस्मै देववषाळस्तु तुभ्यम् सुजातो ज्योतिषा सह शर्म परो धमास दत्स्वाहा वासो अग्न विश्वरोपज्ञ संयायस्व विभावसो उदो तिष्ठस्वध्वरावाणो देव्या धिया दृशे च भासा बृहतासो शुक्वनिराज्ञेयाहि सुशस्तिभिः ऊर्ध्व ओषुण ऊतये तिष्ठा देवो न सविता ऊर्ध्ववाजस्य सनिता यदञ्जभर्वाघद्भर्विह्वया महे स जातो गर्भो असिरोदस्योरग्ने चारुर्विभृत ओषधीषु चित्रस्य शपरितमाग्नस्यक्तोन् प्रमातृभ्यो अधिकनिक्रदद्गोः स्थिरो भववेड्वङ्गाशुर्भववाज्यर्वन् पृथुर्भवसुषदस्त्वमग्ने पुरेशवाहनः शिवो भव प्रजाभ्यो मानुषेभ्यस्त्वमङ्गिरः माद्यावा पृथिवे अभिशोचेर्मान्तरिक्षं मा वनस्पतीन् प्रैतो वाजे कनिक्रदन्नाना दद्रास भस्पत्वा भरन्नग्निं बोरेष्यमापाद्यायोषः पुरा वृषाग्निं वृषणं भरन्नपाङ्गर्भग्समुद्रियम् अग्न आयाहि वीतये ऋतज्ञ सत्यमृतज्ञ सत्यमग्निं बोरेष्यमङ्गिरस्वद्भरामः ओषधय प्रतिमोदध्वमग्निमेतज्ञ शिवमायन्दमभ्यत्र युष्माः यश्चन् विश्वा अनिरा अमे वा निषेदन्नो अपादुर्मतिञ्जाहि ओषधय प्रतिगृह्णेत पुष्पावते सुपिःफलाः अयं वो गर्भाऋत्य प्रत्रज्ञ सधस्थमासदते विपाजसा पृथुनासो शोचानो बाधस्वद्भिषो रक्षसो अमे वोः सुशर्मणो बृहतः शर्मणि श्यामग्नरहग्न स्वहवस्य प्रणेतौ आपोहिष्ठामयो भुवस्तान ऊर्जदधातन महेरणाय चक्षसे यो पश्यवत मोरसस्तस्य भाजयते खनः उशतिरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयधा जनः मित्रः सज्ञसृज्या पृथिवीं भूमिं च ज्योतिषा सह सुजातं जातवेदसमयक्ष्मायत्वा सज्ञसृजामि प्रजाभ्यः रुद्राः सज्ञसृज्या पृथिवीं बृहज्योतिस्समेधिरे तेषां भानुरजस्रयुच्छुक्रो देवेषु रोचते सज्ञसृष्टां वसोभे रुद्रैर्धीरे कर्मण्यां मृदम् हस्ताभ्यां मृद्वें कृत्वा सिने वाले कृणोतु ताम् सिने वाले शोकपर्दासु कुरीरासोपसा साधुभ्यामदिते मह्योघां दधातु हस्तयोः उघां कृणोतु शक्त्या बाहुभ्यामदिदर्धिया माता पुत्रं यथोपस्थे साग्निं बिभर्तु गर्भ
मखस्य शिरोऽसि वसवस्त्वा कृण्वन्त्व गायत्रेण छन्दसाङ्गिरस्वध्रुवासे पृथिव्यासे धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवेर्यज्ञ सजातान्यजमानाय रुद्रास्त्वा गृह्णन्त्वत्रेष्टोभेन छन्दसाङ्गिरस्वध्रुवास्यन्तरिक्षमसि धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवेर्यज्ञ सजातान्यजमानाय आदित्यास्त्वाः गृह्णन्तो जागतेन छन्दसाङ्गिरस्वध्रुवास्य द्यौरासे धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवेर्यज्ञ सजातान्यजमानाय विश्वे त्वा देवा वैश्वानराः कृण्वन्त्वानुष्टुभेन छन्दसाङ्गिरस्वध्रुवासि दिशोऽसि धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवेर्यज्ञ सजातान्यजमानाय आदित्यैरास्नास्य देतिष्ठबिलं गृह्णातु कृत्वा यसामहे मुखां मृण्मये योनिमग्नये पुत्रेभ्यः प्रायच्छददिति श्रपयानिति वसवस्त्वा धूपयन्तो गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वा धूपयन्तो त्रेष्टोभेन छन्दसाङ्गिरस्वत् आदित्यास्त्वा धूपयन्तो जागतेन छन्दसाङ्गिरस्वद्विश्वे त्वा देवा वैश्वानरा धूपयन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत् इन्द्रस्त्वा धूपयतु वरुणस्त्वा धूपयतु विष्णुस्त्वा धूपयतु अधिदिष्ट्वा देवे विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वत्खानत्ववटा देवानां त्वा पत्नीर्देवेर्विश्वदेव्यावतीः पृथिव्या सदस्थे अङ्गिरस्वद्धदतोघ्ये धिषणास्त्वा देवेर्विश्वदेव्यावतीः पृथिव्या सदस्थे अङ्गिरस्वदभिन्ददामुखे वरोत्रेष्ट्वा देवेर्विश्वदेव्यावतीः पृथिव्या सदस्थे अङ्गिरस्वच्छ्रापयन्तोघ्ये गणास्त्वा देवेर्विश्वदेव्यावतीः पृथिव्या सदस्थे अङ्गिरस्वत्पचन्तोघ्ये जनायस्त्वाच्छिन्नपत्रा देवेर्विश्वदेव्यावतीः पृथिव्या सदस्थे अङ्गिरस्वत्पचन्तोघ्ये मित्रस्य जर्षणे धृतो वो देवस्य सानसि द्युम्नं चित्रश्रवस्तमम् देवस्त्वा सवितो पदुसुपाणिस्वं गुरिस्व बाहुरुतशक्त्या अव्याधमाना पृथिव्यामासादिश आपृणाम् मुग्धाय बृहते भवोदोदिष्टध्रुवात्वम् मित्रैतान्त उघां परे दधाम्यभित्या येषामाभेदी वसवस्त्वाच्छृन्दन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वाच्छृन्दन्तु श्रेष्ठोभेन छन्दसाङ्गिरस्वत् आदित्यास्त्वाच्छृन्दन्तु जागतेन छन्दसाङ्गिरस्वत् विश्वे त्वा देवा वैश्वानरा आच्छन्दन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत् आगोतिमग्नं प्रयुजज्ञस्वाहा मनो मेधामग्नं प्रयुजज्ञस्वाहा चित्तं विज्ञातमग्नं प्रयुजज्ञस्वाहा वाच विधृतिमग्नं प्रयुजज्ञस्वाहा
प्रजापतये मनवे स्वाहाग्नये वैश्वानराय स्वाहा विश्वो देवस्य नेतुर्मर्तो पुरेतसख्यम् विश्वो राययेषोऽध्यद्यं नम्रणेत पुष्यसे स्वाहा मासु बिद्धा मासु रिषोऽम्बधृष्णुवीरयस्वसु अग्न्यश्चेदङ्कारिष्यथः दृग्नाः स्वदेव पृथिवी स्वस्तय असुरे माया स्वधया कृतासि युष्टं देवेभ्य इदमस्तु हव्यमरिष्टा त्वमुदीः यज्ञ अस्मिन् उन्नः सर्पिरासुते प्रत्नोः तापरेण्यः सहसस्पुत्रो अद्भुतः परस्य अधे संवतो वरां अभ्यातारा तत्राहमस्मितां अवा परमस्या अपरावतो रोहितश्वयहागहि पुरेष्य परप्रियज्ञात्वं तारामृधः यदग्ने कानि कानि चिदाते दारोणि दध्मसि सर्वं तदस्कुते घृतं तज्जोषस्वयवेष्ट्या यदत्योपजिह्विका यद्वम्रो अतिसर्पते सर्वं तदस्तुते घृतं तज्जोषस्वयवेष्ट्या अहरहरप्रायावम्भरन्तोष्वाय वतिष्ठते घासमस्मै रायस्पोषेण समिषामदन्तोऽग्ने माते प्रतिवेशारिषामा नाभा पृथिव्याः समिधाने अग्नौ रायस्पोषाय सुप्रजास्त्वाय सुवे या मामो देवता सचन्ताम् अपां पृष्ठमसि योनिरग्नः समुद्रमभितस्वं संददन्तु श्रीगुरुभ्यो नमः। हरिः ओम्। वै यज्ञायुधानीति यज्ञ आयुधानि यज्ञम् एव अवेति रुन्धे अथो इति एतत् वै यज्ञस्य रूपं रूपेण एव यज्ञम् अवेति रुन्धे अवभृथ इत्यवभृथः च मे स्वगाकार इति स्वगाकारः च मे इति आह स्वगाकृत्य इति स्वगाकृत्यै अग्निः च मे घर्मः च मे इति आह एतत् वै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य रूपं रूपेण एव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे ऋक् च मे साम च मे इति आह। एतत् वै पशूनां रूपं रूपेण एव पशून् अवेति रुन्धे कल्पान् जुहोति अक्लुप्तस्य क्लुप्त्यै युग्मदयुजे इति युग्मत् अयुजे जुहोति मिथुनत्वायेति मिथुनत्वाय उत्तरावती इत्युत्तरावती भवतः अभिक्रान्त्य इत्यभिक्रान्त्यै एका च मे तिस्रः च मे इति आह। देवछन्दसमिति देवाछन्दसम् वै एका च तिस्रः च मनुष्यछन्दसमिति मनुष्यछन्दसं चतस्रः च अष्टौ च देवछन्दसमिति देवाछन्दसं च एव मनुष्यछन्दसमिति मनुष्यछन्दसं च अवेति रुन्धे एति त्रयस्त्रिगंशत इति त्रयः त्रिगंशतः जुहोति त्रयस्त्रिगंशदिति त्रयः त्रिगंशत् वै देवता आह एव अवेति रुन्धे एति अष्टाचत्वारिगंशत इत्यष्टाचत्वारिगंशतः जुहोति अष्टाचत्वारिगंशदक्षरेत्यष्टाचत्वारिगंशत् अक्षरा जगति जागताः पशवः जगत्या एव अस्मै पशून् अवेति रुन्धे एवाजः च प्रसव इति प्रासवः च इति द्वादशं जुहोति द्वादशामासा आह संवत्सर इति संवत्सरः
संवत्सर इति संवत्सरे एव प्रतीति तिष्ठति अग्निः देवेभ्यः अपेति अक्रामत् भागधेयमिति भागाधेयम् इच्छमानः तं देवाः अब्रुवन् उपेति नः एति वर्तस्व हव्यं नः वः इति सः अब्रवीत् परं वृणै मह्यम् एव वाजप्रसवीयमिति वाजा प्रसवीयं जुहवन् इति तस्मात् अग्नये वाजप्रसवीयमिति वाजा प्रसवीयं जुह्वति यत् वाजप्रसवीयमिति वाजा प्रसवीयं जुहोति अग्निम् एव तत् भागधेयेनेति भागाधेयेन समिति अर्धयति अथो इति अभिषेक इत्यभिषेकः एव अस्यासः चतुर्दशभिरिति चतुर्दशभिः जुहोति सप्त ग्राम्याः ओषधयः सप्त आरण्याः उभयीषाम् अवरुद्ध्य इत्यवरुद्ध्यै अन्नस्यान्नस्येत्यन्नस्य अन्नस्य जुहोति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अवरुद्ध्य इत्यवरुद्ध्यै औदुम्बरेण स्रुवेण जुहोति ऊर्क् वै उदुम्बरः ऊर्क् अन्नम् ऊर्जा एव अस्मै ऊर्जम् अन्नम् अवेति रुन्धे अग्निः वै देवानाम् अभिषिक्त इत्यभिषिक्तः अग्निचिदित्यग्निचित् मनुष्याणाम् तस्मात् अग्निचिदित्यग्निचिते वर्षत् न धावेत् अवरुद्धमित्यवरुद्धम् हि अस्या अन्नम् इव खलु वै वर्षं यत् धावेत् अन्नाद्यादित्यन्न अद्यात् धावेत् उपावर्तेतेत्युपावर्तेत अन्नाद्यमित्यन्न अद्यम् एव अभीति उपावर्तत इत्युपावर्तते नक्तोषासा इति कृष्णायै श्वेतवत्साय इति श्वेतवत्सायै पयसा जुहोति अह्ना एव अस्मै रात्रिं प्रेति दापयति रात्र्या अहः अहोरात्रे इत्यहः रात्रे एव अस्मै प्रत्यय इति कामम् अन्नाद्यमित्यन्न अद्यं दुहाते इति राष्ट्रभृत इति राष्ट्रभृतः जुहोति राष्ट्रम् एव अवेति रुन्धे षट्भिरिति षट्भिः जुहोति षट् वै ऋतवः ऋतुषु एव प्रतीति तिष्ठति भुवनस्यापते इति रथमुख इति रथमुखे पञ्च आहुतिरित्याहुतिः जुहोति वज्रः वै रथः वज्रेण एव दिशः अभीति जयति अग्निचितमित्यग्निचितं ह वै अमुष्मिन् लोके वातः अभीति पवते वातनामानीति वातनामानि जुहोति अभीति एव एनम् अमुष्मिन् लोके वातः पवते त्रीणि जुहोति त्रयः इमे लोकाः एभ्यः एव लोकेभ्यः वातम् अवेति रुन्धे समुद्रः असीनभस्वान् इति आह एतत् वै वातस्य रूपम् रूपेण एव वातम् अवेति रुन्धे अञ्जलिना जुहोति न हि एतेषाम् अन्यथा आहुतिरित्याहुतिः अवकल्पत इत्यवकल्पते सुवर्गायेति सुवहागाय वै लोकाय देवरथ इति देवरथः युज्यते यत्राकूतायेति यत्र आकूताय मनुष्यरथ इति मनुष्यरथः एषः खलु वै देवरथ इति देवरथः यत् अग्निः अग्निं युनज्मि शवसा घृतेन इति आह युनक्ति एव एनं सः एनं युक्तः सुवर्गमिति सुवहागं लोकम् अभीति वहति यत् सर्वाभिः पञ्चभिरिति पञ्चाभिः युञ्ज्यात् युक्तः अस्य अग्निः प्रच्युत इति प्रच्युतः स्यात् अप्रतिष्ठिता इत्यप्रतिष्ठिताः आहुतय इत्याहुतयः स्युः अप्रतिष्ठिता इत्यप्रतिष्ठिताः स्तोमा आह अप्रतिष्ठितानीत्यप्रतिष्ठितानि उक्तानि तिसृभिरिति तिसृभिः प्रातः सवन इति प्रातः सवने अभीति मृषति त्रिवृदिति त्रिवृत् वै अग्निः यावान् एव अग्निः तं युनक्ति यथा अनसि युक्ते आधीयत इत्याधीयते एवम् एव तत् प्रतीति आहुतय इत्याहुतयः तिष्ठन्ति प्रतीति स्तोमा आह प्रतीति उक्तानि यज्ञायज्ञस्य स्तोत्रे द्वाभ्याम् अभीति मृषति एतावान् वै यज्ञः यावान्
अग्निष्टोम इत्यग्नि स्तोमः भूमा तु वै अस्य अतः ऊर्ध्वः क्रियते यावान् एव यज्ञः तम् अन्ततः अन्वारोहतीत्यनु आरोहति द्वाभ्याम् प्रतिष्ठित्य इति प्रतिस्थित्यै एकया अप्रस्तुतमित्यप्रस्तुतं भवति अथ अभीति मृषति उपेति एनम् उत्तर इत्युत्तरः यज्ञः नमति अथो इति सन्तत्या इति सन्तत्यै प्रेति वै एषः अस्मात् च्यवते यः अनिष्टे आहुति अनुश्चिनुते प्रतीति आहुतय इत्याहुतयः तिष्ठन्ति न यज्ञः परा भवतीति परा भवति न यजमानः अष्टौ उपेति दधाति अष्टाक्षरेत्यष्टा गायत्रेण एव एकशः द्वादश जागतेन छन्दोभिरिति छन्दःभिः एव एनम् वै पुनराधेय इति पुनः आधेयः एवं पुनश्चितिरिति पुनः चितिः यः अज्ञाधेयेनेत्यग्नि आधेयेन न न चेतव्या इति रुद्रः वै एषः यत् अग्निः यथा व्याघ्रं सुप्तं बोधयति तादृक् एव तत् अथो इति खलु इति यथा तेन न आर्ध्नोत् सः चितिं चिनुते ऋद्ध्यै छन्दश्चितमिति छन्दः चितं छिन्वीत पशुकाम इति पशुकामः पशवः वै छन्दागुंसि पशुमानिति पशुमान् एव भवति श्येन चितमिति श्येन चितं छिन्वीत सुवर्गकाम इति सुवर्गकामः श्येनः वै वयसां पतिष्ठः श्येनः एव भूत्वा सुवर्गमिति सुवहागं लोकं पतति कङ्कचितमिति कङ्काचितं छिन्वीत यः कामयेत शीर्षण्वानिति शीर्षण्वान् अमुष्मिन् लोके स्याम् इति शीर्षण्वानिति शीर्षण्वान् एव अमुष्मिन् लोके भवति अलजचितमित्यलजचितं छिन्वीत चतुःसीतमिति चतुःसीतं प्रतिष्ठाकाम इति प्रतिष्ठाकामः चतस्रः दिशः दिक्षु एव प्रतीति तिष्ठति प्रउगचितमिति प्रउगचितं छिन्वीत भ्रातृव्यवानिति भ्रातृव्यवान् प्रेति एव भ्रातृव्यान् नुदते छिन्वीत यः कामयेत प्रेति जातान् भ्रातृव्यान् नुदेय प्रतीति जनिष्यमानान् इति प्रेति एव जातान् भ्रातृव्यान् नुदते प्रतीति जनिष्यमानान् रथचक्रचितमिति रथचक्रचितं छिन्वीत भ्रातृव्यवानिति भ्रातृव्यावान् वज्रः वै रथः वज्रम् एव भ्रातृव्येभ्यः प्रेति हरति द्रोणचितमिति द्रोणचितं छिन्वीत अन्नकाम इत्यन्नकामः द्रोणे वै अन्नं भ्रियते स योनीति सा योनि एव अन्नम् अवेति रुन्धे समूह्यमिति समूह्यं छिन्वीत
पशुकाम इति पशुकामः पशुमान् इति पशुमान् एव भवति परिचाय्यमिति परिचाय्यं चिन्विता ग्रामकाम इति ग्रामकामः ग्रामी एव भवति श्मशानचितमिति श्मशानचितं चिन्विता यः कामयेत पितृलोक इति पितृलोके रुध्नुयाम् इति पितृलोक इति पितृलोके एव रुध्नोति विश्वामित्रजमदग्नि इति विश्वामित्रजमदग्नि वसिष्ठेन अस्पर्धेताम् सः एताः जमदग्निः विहव्या इति विहव्याः अपश्यत् ताः उपेति अधत्ता ताभिः वै सः वसिष्ठस्य इन्द्रियं वीर्यम् अवृङ्क्ता यत् विहव्या इति विहव्याः उपदधातीत्युपादधाति इन्द्रियम् एव ताभिः वीर्यं यजमानः भ्रातृव्यस्य वृङ्क्ते एहोतुः धिष्णिये उपेति दधाति यजमानायतनमिति यजमान आयतनं वै होता अस्वे एव अस्मै आयतन इत्या आयतने इन्द्रियं वीर्यम् अवेति रुन्धे द्वादश उपेति दधाति द्वादशाक्षरेति द्वादश अक्षर जगति जागताः पशवः जगत्या एव अस्मै पशून् अवेति रुन्धे अष्टावष्टावित्यष्टौ अष्टौ अन्येषु धिष्णियेषु उपेति दधाति अष्टाशफा इत्यष्टाशफाः पशवः पशून् एव अवेति रुन्धे षट् मार्जालीये षट् वै ऋतवः ऋतवः खलु वै देवाः पितरः ऋतून् एव देवान् पितॄन् प्रीणाति पवस्वावाजसातय इति वाजसातये इति अनुष्टुगित्यनुस्तुक् प्रतिपदिति प्रतिपत् भवति तिस्रः अनुष्टुभ इत्यनुस्तुभः चतस्रः गायत्र्यः यत् तिस्रः अनुष्टुभ इत्यनुस्तुभः तस्मात् अश्वः त्रिभिरिति त्रिभिः तिष्ठन् तिष्ठति यत् चतस्रः गायत्र्यः तस्मात् सर्वान् चतुरः पदः प्रतिदधदिति प्रतिदधत् पलायते परमा वै एषा छन्दसां यत् अनुष्टुगित्यनुस्तुक् परमः चतुष्टोम इति चतुः स्तोमः स्तोमानां परमः त्रिरात्र इति त्रिरात्रः यज्ञानां परमः अश्वः पशूनां परमेण एव एनं परमतां गमयति एकविगुंशमित्येकविगुंशम्
విజ్ఞానం ప్రజ్ఞానం జ్ఞానం కల్పమానం ప్రకల్పమానముపకల్పమానముపక్లుప్తం క్లుప్తం శ్రేయో వసీయ ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాతపగ్స్తపన్నభితపన్న రోచనో రోచమాన శోభన శోభమాన కళ్యాణ. శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని.
वायुमती इति वायुमती श्वेतवती इति श्वेतवती याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः सतेजस्त्वाजेति सतेजः त्वाजा हिरण्यगर्भ इति हिरण्यगर्भः समिति अवर्तत अग्रे इति आघारमित्या आघारम् एति घारयति प्रजापतिरिति प्रजापतिः वै हिरण्यगर्भ इति हिरण्यगर्भः प्रजापतेरिति प्रजापतेः अनुरूपत्वाजेत्यनुरूपात्वाजा सर्पाणि वै एषः रूपाणि पशूनां प्रति एति लभ्यते यत् श्मश्रुणः तत् पुरुषाणां रूपं यत् तूपरः तत् अश्वानां यत् अन्यतो दन्नित्यन्यतः दन् तत् गवां यत् अव्याः इवाशफाः तत् अवीनां यत् अजः तत् अजानां वायुः वै पशूनां प्रियं धामा यत् वायव्यः भवति एतम् एव एनम् अभीति सञ्जानाना इति संजानानाः पशवः उपेति तिष्ठन्ते वायव्यः कार्याः प्राजापत्या इति प्राजापत्याः इति आहुः यत् वायव्यं कुर्यात् प्रजापतेरिति प्रजापतेः इयात् यत् प्राजापत्यमिति प्राजापत्यं कुर्यात् वायोः इयात् यत् वायव्यः पशुः भवति तेन वायोः न एति यत् प्राजापत्य इति प्राजापत्यः पुरोडाशः भवति तेन प्रजापतेरिति प्रजापतेः न एति यत् द्वादशकपाल इति द्वादशकपालः तेन वैश्वानरात् न एति आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं निरिति पपति दीक्षिष्यमाणः अग्निः सर्वाः देवताः विष्णुः यज्ञः देवताः च एव यज्ञं च एति रभते अग्निः अवमः देवतानां विष्णुः परमः यत् आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं निर्पपतीति निहीवपति देवताः एव उभयतः परिगृह्येति परिगृह्य यजमानः अवेति रुन्धे पुरोडाशेन वै देवाः अमुष्मिन् लोके आर्ध्वन् चरुणा अस्मिन् यः कामयेत अमुष्मिन् लोके रुध्नुयाम् इति सः पुरोडाशं कुर्वीत अमुष्मिन् एव लोके रुध्नोति यत् अष्टाकपाल इत्यष्टाकपालः तेन आग्नेयः ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवेशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा